गङ्गातरङ्गमणीयजटाकनापम् गौरीनिरन्तरविभूषित वामभागम् नारायणप्रियमनङ्गमदापहारं वाराणसी पुरपतिं भज वाचामगोचरमनेकगुणस्वरूपम् वागीश पादपीठम् वामेन विग्रहरणवेन कलत्रवन्तम् वाराणसीपुरपतिम् भज विश्वनाथम् भूतादितं भुजगभूषणभूषिताङ्गम् व्याघ्रा भरदरजटिलं त्रिनेत्रम् पाशान्कुशाभयवरप्रदशूलपाणिं वाराणसी पुरपतिं भज विश्वनाथम् शीतांशुशोभितकिरीटविराजमानं पारचित बासुर नागादिपारचितबासुरकर्णपुरम् वाराणसीपुरपतिं भज विश्वनाथं पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं दनुजपुङ्गवपन्नगानां दावाननं मरणशोकजराटवीनां वाराणसीपुरपतिं भज विश्वनाथ तेजोमय स्वगुणनिर्गुणमद्वितीयम् आनन्दकन्दमराजितमप्रमेयं नादात्मकं सकलनिष्कलमात्मरूपं वाराणसीपुरपतिं पुरपतिं भज विश्वनाथम् आशां विहाय परहृत्य परस्य निन्दा पापेरतिं च सुनिवार्यमनं समौधौ आदाय हृत्कमलमध्यगतं परेशं वाराणसी पुरपतिं भज विश्वनाथं रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गरलाभिरामं वाराणसी पुरपतिं भज विश्वनाथं वाराणसी पुरपतेस्तवनं शिवस्य वाक्यातमष्टकमिदं पठते मनुष्य विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् संप्राप्य देह विलये लभते च